ओम मनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणस्य तत्र इकारान्तशब्देषु भवामः। प्रकरणस्यास्य अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र ऊनसप्ततितमः पाठः अथवा नवषष्टितमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयम् आदौ नलुमताङ्गस्य इति सूत्रं पठितवन्तः। तत्र कति जस् कति शस् इत्यवस्थायां षड्भ्यो लुक् इत्यनेन जश्शसोः लुक् विधीयते। ततः लुप्ते जसि लुप्ते च शसि तत्र जसं निमित्तीकृत्य कार्यम् अथवा शसं निमित्तीकृत्य कार्यं यद् भवति तत् प्राप्तं भवति। तच्च प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सूत्रेण उक्तं भवति। प्रत्ययलुप्ते अपि तदाश्रितं कार्यं स्यात् इति। परन्तु अस्माभिः पठितं नलुमताङ्गस्य नाम लुमताशब्देन लुप्ते तन्निमित्तम् अङ्गकार्यं न स्यात्। लुक्ष्लु लुप् एते त्रयः लुमन्तः भवन्ति इति अपि तत्र पठितम्। एवञ्च अङ्गकार्यं वर्तते जसि च। तत् अङ्गकार्यं तत्र जसि लुप्ते सति शसि च लुप्ते सति नैव प्रवर्तते इति अस्माभिः तत्र पठितम्। अतः तत्र कति कति इति रूपद्वयं प्रथमाबहुवचने द्वितीयबहुवचने च साधितम्। एवञ्च कतिभिः कतिभ्यः कतिभ्यः कतीनां कतिषु इत्येते अपि प्रयोगाः अस्माभिः तत्र पठिताः। तदनन्तरं मूले उक्तं यत् अस्मद्युष्मत् षट्संज्ञकाः त्रिषु अपि स्वरूपाः नाम त्रिषु अपि लिङ्गेषु समानरूपाः भवन्ति इति। त्रिशब्दः नित्यबहुवचनान्तः इति तत्र उक्तम्। अतः त्रिशब्दविषये विशेषः उक्तः। त्रयः त्रीन् त्रिभिः त्रिभ्यः त्रिभ्यः इत्येवं रीत्या प्रथमातः पञ्चमीं यावत् रूपाणि भवन्ति। षष्ठीविभक्तौ तु तत्र भवति विशेषः। स च विशेषः त्रयस्त्रयः इत्यनेन सूत्रेण उक्तः। तत्रोक्तं यत् त्रिशब्दस्य त्रयादेशः स्यात् आमि नाम आमि परतः त्रि इति यः शब्दः तस्य स्थाने त्रय इति आदेशः भवति। तदनन्तरं नुट् भवति, तदनन्तरं दीर्घः भवति, त्रयाणाम् इति रूपं सिद्धं भवति इति अस्माभिः पठितम्। ततः उक्तं गौणत्वे तु नेति केचित् इति। नाम यदा त्रिशब्दः गौणः भवति बहुव्रीहि समासे, यतः अन्यपदार्थप्रधानत्वं बहुव्रीहेः भवति। अतः तादृशगौणत्वे तु न किन्न अर्थात् तत्र त्रेस्त्रयः इति त्रयादेशः त्रिशब्दस्य स्थाने न भवति इति केचित् इति केचन कथयन्ति इति भावः। तत्र प्रियत्रीणाम् इति उदाह्रियते। एतावान् विषयः अस्माभिः पठितः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिद्वयम् इत्थमासीत्। त्रिशब्दस्य उपसर्जनत्वे त्रयस्त्रयः इति न भवति इति केचिदाहुः इत्यर्थः इति केचित् कथयन्ति इत्यर्थः। गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इति न्यायात् इति भावः। गौणमुख्ययोः मुख्ये एव कार्यसम्प्रत्ययः भवति इति, कार्यस्य प्रवर्तनं विधानं वा भवति इति
तत्र अस्माभिः तस्य अर्थः दृष्टः। परन्तु तद् अन्येषां यद् मतं वर्तते प्रियत्रीणाम् इति, अस्मिन् विषये तत्र त्रयसादेशः न भवति उपसर्जनत्वे, नाम गौणत्वे त्रयादेशः न भवति इति यदुच्यते कैश्चित्, तत्तु दीक्षितस्य नाभिमतं। सः अग्रे विचारान्तरं कथयन् अस्ति। मूले उक्तवान् वस्तुतस्तु प्रियत्रयाण इत्येव। इतः अग्रे अस्माभिः पठनीयम् अस्ति अधुना। एवञ्च तत्र एतावान् विषयः अस्माभिः गते पाठे पठितः। अधुना अदन्तपुल्लिङ्गप्रकरणस्यास्य तत्र 70तमः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र किं कथयति इति चेत्, आम्, वस्तुतस्त्विति व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति। वस्तुतस्तु प्रियत्रयाणां कथयति व्याख्याता अग्रे, प्रियत्रयाणाम् इत्येव रूपं वस्तुत्वेन ज्ञेयम् इत्यर्थः। वस्तुतः प्रकृते प्रियत्रयाणाम् इत्येव रूपं भवति इति। अर्थात् किम् अस्य अभिप्रायः इतोपि स्पष्टतया उच्यमानः वर्तते। प्रामाणिकम् इति यावत्, नाम प्रियत्रयाणाम् इत्येव रूपं प्रामाणिकं भवति इति कथयति। गौणमुख्यन्यायस्त्वत्र न प्रवर्तते इति, नाम गौणमुख्ययोर्मुख्ये कारे सम्प्रत्ययः इति योऽयं न्यायः, तस्य न्यायस्य अत्र प्रवृत्तिरेव न भवति। कुतः? तस्य पदकार्ये एव प्रवृत्तेः। गौणमुख्ययोर्मुख्यकारे सम्प्रत्ययः इति न्यायः पदकार्ये एव प्रवर्तते, पदकार्यपक्षे एव तस्य प्रवर्तनं भवति। ततः अग्रे कथयति, अत एव उपसर्जनानां सर्वनामत्वप्रतिषेधः आरब्धः वार्तिककृता इति। उपसर्जनसंज्ञकाः ये भवन्ति तेषाम् अतः कृत्वा एव सर्वनामत्वस्य प्रतिषेधः आरब्धः। केन स्मरन्ति इति चेत् संज्ञोपसर्जनीभूता स्नुसर्वादयः इत्यनेन, एवं किल। अत एव प्रियतिस्रेत्यादौ तिस्रादयः भाष्ये उदाहृताः सङ्गच्छन्ते इत्यन्यत्र विस्तरः इति। नाम भाष्ये प्रियतिस्रः, एवं खलु, एतादृशाः तत्र आदेशाः उदाहृताः, एतादृशाः प्रयोगाः भाष्ये दृश्यन्ते। प्रियतिस्र इति तिस्रादयः, तिस्र इति शब्दे अपि तत्र प्रायः अचिररितः इति वा अन्यद्वा, सत्यं तदेव। किमुच्यते तेन अचिररितः इत्यनेन? तिसृ चतस्र एतयोः ऋकारस्य रेफादेशः स्यादचि इति, एवं खलु। अथ तिस्रः न ऋवर्णस्य स्थाने रेफादेशः भवति इति इत्युच्यते। अचपरकत्वं यदा भवति तदा तर्हि कथयति, अतएव प्रियतिस्रा इत्यादयः, एवं खलु। तिस्रः प्रियतिस्र इत्यादयः, तिस्रादयः इत्यादौ, नाम इत्यादिषु प्रयोगेषु तिस्रादयः भाष्ये उदाहृताः सङ्गच्छन्ते, नाम तेषामपि सङ्गतिः भवति। अत्र कथं सङ्गतिः? नाम प्रियाः तिस्रः यस्य, एवं खलु, सः प्रियतिस्रः, एवं खलु। तर्हि बहुव्रीहावपि अत्र अचिरऋतः इत्यनेन ऋवर्णस्य स्थाने रेफादेशः दृश्यते, यः केवलस्य तिस्रि इति शब्दस्यापि भवति। अर्थात् अत्र विद्यमानस्य गौणस्यापि अयं रेफादेशः दृश्यते अचिरऋतः इत्यनेन। तर्हि यथा तत्र एवं रीत्या प्रयोगः उक्तः वर्तते, तद्वत् प्रकृते अपि गौणे अपि
त्रिशब्दस्य त्रयादेशः भवितुम् अर्हत्येव खलु। भाष्येऽपि तादृशाः प्रयोगाः दृश्यन्ते। प्रथमं कारणं किमुक्तम्? अतएव उपसर्जनानां सर्वनामत्वप्रतिषेधः आरब्धः वार्तिककृता इति खलु। संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति। उपसर्जनाः नाम गौणाः, गौणमुख्ययोर्मुख्यकार्यसम्प्रत्ययः, मुख्यैव कार्यसम्प्रत्ययो भवति गौणेन भवति इति खलु उच्यते। तर्हि गौणमुख्यन्यायस्य यदि प्रवृत्तिः तत्र स्यात् उपसर्जनेषु अर्थात् गौणेषु, तर्हि गौणमुख्ययोर्मुख्यकार्यसम्प्रत्ययः इत्यस्य तत्र अप्रवृत्त्या नाम तेन न्यायेन एव तत्र कार्यस्य प्रवृत्तिः न भवति स्म। अतः उपसर्जनानां सर्वनामसंज्ञायाः निषेधस्य कथनस्य अपेक्षा एव का न खलु भवति स्म। उपसर्जनानां निषेधस्य कथनस्य अपेक्षैव न भवति स्म इत्येवं खलु। अन्यथा गौणमुख्यन्यायेनैव प्रवृत्तिः भवति स्म। गौणमुख्ययो मुख्यकार्यसम्प्रत्ययः, उपसर्जनस्तु गौणभूतः। अतः तत्र एतन्न्यायोपस्थित्यैव सर्वनामसंज्ञा न भवति स्म। तथापि उपसर्जनानां सर्वनामसंज्ञायाः निषेधः वार्तिककृता उक्तः। अतः तस्यायं निषेधः अपि ज्ञापयति यत् प्रकृते उपसर्जनानां सन्दर्भे गौणमुख्योर्मुख्यकार्यसम्प्रत्ययः इति न्यायः न प्रवर्तते। सोऽयं न्यायः पदकार्ये एव प्रवर्तते, उपसर्जनविषयकः सः न्यायः न। अतः प्रियत्री इत्यत्रापि तत्र उपसर्जनत्वम् अस्ति चेदपि गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः इति न्यायः न प्रवर्तते। अतः तत्र त्रयादेशः भवितुम् अर्हति इत्यत्र वार्तिककृतस्य तत्र संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्यत्र उपसर्जनग्रहणम्, अपि च भाष्ये प्रियतिस्रादयः प्रयोगाश्च प्रमाणभूताः भवन्ति इति अन्यत्र विस्तरः। नाम इति एवं रीत्या विस्तरेण अन्यत्र अयं विषयः प्रतिपादितः वर्तते इति व्याख्यात्रा अत्र उक्तं। किञ्च मूले तु वस्तुतस्तु प्रियत्रयाणाम् इत्येव उक्तं, परन्तु वस्तुतस्तु प्रियत्रयाणाम् इति यदि उच्यमानं वर्तते तर्हि निश्चयेन तत्र तस्य व्याख्यानमपि वक्तव्यं, परन्तु कौमुदीग्रन्थे तद्व्याख्यानं न उक्तं भवति। नाम वस्तुतस्तु प्रियत्रयाणाम् इति उच्यते सत्यं, परन्तु कुतः इति जिज्ञासा भवति। तस्याः जिज्ञासायाः व्याख्यात्रा समाधानं कृतं। यद्यपि प्रौढमनोरमा इत्यादिषु ग्रन्थेषु तस्य कुतः इत्यस्य उत्तरं निश्चयेन भवत्येव। अत्र तु सिद्धान्तकथनम् उक्तं, व्याख्यानम् अथवा इतोपि विस्तारः उद्ग्रन्थेषु कृतः भवति, परन्तु व्याख्यात्रा सरलरीत्या अस्माकं कृते बोधितमिदं। समीचीनम् इति त्रिशब्दविषये अत्र विशेषः उक्तः। अधुना तत्र अग्रे द्विशब्दविषये विशेषः उच्यमानः वर्तते। यथा द्विशब्दः इकारान्तेषु अन्यतमः, पुनः पुल्लिङ्गे अपि भवति द्विशब्दः, अतः कृत्वा द्विशब्दविषये उच्यमानं वर्तते। तत्र व्याख्यात्रा उच्यते अथ द्विशब्दे विशेषमाः द्विशब्द इति मूले पश्यन्तु। द्विशब्दः नित्यं द्विवचनान्तः इति, तस्य द्वित्वनियतत्वादिति भावः इति। नाम तस्य द्वित्वस्य नाम कस्य द्विशब्दस्य, नाम द्विशब्दे यद्द्वित्वं वर्तते तस्य नियतत्वं भवति। नाम नित्यतया द्विवचनार्थमेव द्विशब्दः प्रयुज्यते इति भावः। तर्हि एकवचनस्थः वा बहुवचनस्थो वा प्रत्ययः द्विशब्दात् नोत्पद्यते। अतः तत्र द्वि औ इति स्थिते, तदेव व्याख्यात्रापि उच्यमानं वर्तते। द्वि औ इत्यवस्थायां
तत्र अग्रिमं कार्यं विशिष्टं किञ्चन कर्तव्यं वर्तते। अतः तत्कार्यसम्बद्धं सूत्रम् अग्रे इदानीम् उपस्थापयन् अस्ति ग्रन्थकारः। सूत्रं वर्तते एवं त्यदादीनामः इति। तत्र वयं पश्यन्तः स्मः त्यदादीनाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। अह इति प्रथमान्तं पदं भवति। द्वे पदे अस्मिन् सूत्रे वर्तेते। तत्र त्यदादिनामः इत्यस्य विग्रहः कथं कर्तव्यः इति चेत् त्यद् आदौ अथवा त्यद् आदिः येषां ते त्यदादयः तेषां त्यदादीनाम् इत्येवं बहुव्रीहिः अत्र भवति। प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तद् ग्रन्थकारेण उच्यमानं वर्तते। पश्यन्तु, अष्टन आ न व्याख्यात्र उच्यमानं वर्तते। अष्टम आविभक्तौ इत्यतः विभक्तौ इत्यनुवर्तते। तस्मात् सूत्रात् विभक्तौ इत्यस्य अनुवर्तनं भवति। समीचीनं। ततः सूत्रार्थः उच्यते। मूले पश्यन्तु, येषाम् इत्यस्य व्याख्यानं करोति अथवा बोधनं करोति व्याख्याता। त्यदादीनाम् इत्यर्थः एवं खलु। अत्रैव त्यदादयः स्मर्तव्याः सम्यक्तया। वयं जानीमः सर्वादिगणे 35 शब्दाः वर्तन्ते। तेषु 35 शब्देषु तत्र अन्तरं बहिर्योगोपसंज्ञानयोः इति सूत्रानन्तरं नाम इति गणसूत्रानन्तरं त्यद् तद् यद् एतद् इदम् अदस् एकद्वियुष्मद् अस्मद् भवतु किम् इत्येते शब्दाः पठिताः वर्तन्ते। येषु त्यद् इति शब्दादारभ्य त्यदादिगणस्य आरम्भः भवति। समीचीनं। तद् व्याख्याता किं कथयति? त्यदादीनाम् इत्यर्थः अग्रे कथयति त्यद् आदिः येषाम् इति विग्रहः। तच्च अस्माभिः उक्तमेव अग्रे। अन्तादेशः इति अलोन्त्यपरिभाषा लभ्यः। मूले पश्यन्तु, येषाम् अकारः अन्तादेशः स्याद् विभक्तौ इत्युच्यते। त्यदादिगणे पठिताः सन्ति ये शब्दाः, तेषां शब्दानां यः अन्तादेशः नाम अन्ते यः वर्णः तस्य स्थाने अकारादेशः एवं खलु। सूत्रार्थकरणसमये उक्तं खलु, अकारः अन्तादेशः। यदा त्यद् इति अस्ति तस्य अन्ते दकारः अस्ति, तस्य दकारस्य स्थाने अ इति आदेशः भवति। त्य अ इति स्थितिः जायते। ततः परं किं कर्तव्यं तत्तु अग्रे ज्ञास्यते। वस्तुतः वयं तु द्विशब्दविषये चिन्तयन्तः स्मः। द्विशब्दोऽपि त्यदादिगणे पठितः शब्दः एव। अथ द्वि औ इत्यवस्थायां द्वि इत्यत्र यः इकारः तस्य स्थाने वस्तुतः अकारः भवति। द्व औ इति स्थितिः जायते। समीचीनं। ततः अग्रे कथयति विभक्तौ किं नाम ततः पूर्वमुक्तं खलु अन्तादेशः अलोन्त्यपरिभाषा लभ्यः। नाम अलोन्त्यस्य कोऽर्थः? षष्ठीनिर्दिष्टस्य अन्त्यस्याल आदेशस्य। नाम अन्त्यस्य अलः स्थाने एव आदेशः भवति। अयमादेशः अपि नाम अ इति आदेशोऽपि षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः भवति। तर्हि त्यदादयः ये वर्तन्ते तेषु यः अन्त्यः स्वरः अथवा अन्त्यं व्यञ्जनं तस्य अथवा अन्त्यः वर्णः यः कोऽपि तस्य स्थाने एव अ इति आदेशो भवति इति भावः। समीचीनं। ततः कथयति अग्रे विभक्तौ किम् उपरि उक्तं खलु त्यदादिनाम् अकारान्तः आदेशः स्यात् विभक्तौ। विभक्तौ इति अष्टन आविभक्तौ इत्यतः तत्र अनुवर्तनं स्वीकृतं किल। अतः कथयति
तत्फलं स्वमोर्नपुंसकादिति लुकि अत्वन्न। नाम विभक्तौ परतः एव। विभक्तिः यदा परतः भवति तदैव अत्र अकारान्तादेशः भवति। कथयति स्वमोर्नपुंसकादिति लुकि अत्वन्न। नाम स्वमोर् तत्फलम् इत्यस्मिन् प्रयोगे एकः प्रयोगः कः तत्फलम्। तत्फलम् एतदनन्तरम् इत्यत्र इति अध्याहृत्य योजनीयं। तत्फलम् इति प्रयोगे स्वमोर्नपुंसकात् नाम नपुंसकलिङ्गे विद्यमानात् सु अपि च अम् इत्यनयोः लोपः भवति इति लुकि अत्वन्न। नाम एतेन यदा लुक् भवति, विभक्तेः लुक् यदा भवति तदा तत् इत्यत्र यः तकारः वर्तते तस्य स्थाने अत्वन्न भवति, अन्यथा त अत तं फलम् इति अनिष्टं रूपं भवति स्म। तद्मा भूत् इति एतदर्थं विभक्तौ इत्युक्तं। नाम विभक्तिः साक्षात् परतः विद्यमाना तत्र स्यात्। एवं खलु, तदा एव अयम् अन्तादेशः भविष्यति, नान्यथा। इदानीं तत्र त्यदादयः के इत्यस्मिन् विषये अपि ज्ञातव्यं वर्तते। किं त्यदादिशब्दः यः सर्वादिगणे पठितः वर्तते तस्मात् शब्दात् अनन्तरं तत्र ये केऽपि शब्दाः वर्तन्ते गणे ते सर्वे अपि तत्र त्यदादयः एव सन्ति वा इति चेत् तथा न। तर्हि के शब्दाः त्यदादयः सन्ति इति चेत् तत्र कथयति मूले पश्यन्तु। व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति द्विपर्यन्तानामिति। मूले पश्यन्तु द्विपर्यन्तानामेवेष्टिः इति। द्विपर्यन्तानामेव अत्र इष्टिः। नाम त्यद् इति शब्दादारभ्य द्विशब्दं यावत् कथं भवन्ति शब्दाः त्यद् तद् यद् एतद् इदम् अदस् एक द्वि एते अष्टशब्दाः एव त्यदादयः सन्ति इत्युच्यते। द्विपर्यन्तानामेव एष्टिः। ततः अनन्तरं युष्मद् अस्मद् भवतु किम् एते चत्वारः शब्दाः ये अवशिष्टाः एतेषां चतुर्णां तु तत्र त्यदादित्वं न भवति। नाम त्यदादिगणे पाठः नानुमन्यते। एवं खलु, अतः प्रकृते त्यदादयः अष्टशब्दाः एव द्विपर्यन्ताः। नाम द्वि इति शब्दं यावत् पर्यन्ताः सन्ति ये शब्दाः तेषामेव त्यदादिगणे अन्तर्भावः अथवा ते एव त्यदादयः भवन्ति इति भावः। कथयति सर्वादिगणे ये त्यदादयः पठिताः तदेव या व्याख्या अधुना कृता सा एव अस्ति अत्र अग्रे उच्यमाना। सर्वादिगणे ये त्यदादयः पठिताः तेषाम् इह द्विपर्यन्तानामेव ग्रहणे भाष्यकारस्य इच्छा इत्यर्थः। द्विपर्यन्तानाम् एव इष्टिः। इष्टिः अर्थात् इच्छा वर्तते कस्य? भाष्यकारस्य। भाष्यकारश्च कुतः इच्छां करोति? यतः तावतामेव त्यदादिः अथवा त्यदादिगणः इति नाम विधेयः। ततः अपि बहिर्भूतानाम् अस्मद् युष्मद् भवतु किम् इत्यादीनां चतुर्णामपि त्यदादि तत्र त्यदादित्वं यदि तत्र उच्येत तर्हि अनिष्टं प्रसरेत्, अनिष्टानि रूपाणि लभ्येरन्। ते यथा न स्युः। अतः तत्र भाष्यकारेण आदौ एव उच्यते भाष्यवार्तिकमिदं। द्विपर्यन्तानाम् एव एष्टिः। द्विपर्यन्तानां षष्ठ्यन्तं पदं भवति। एव इति अव्ययपदं भवति। एष्टिः इति च प्रथमान्तं भवति। नाम तत्र सर्व इत्यतः आरभ्य नैव त्यद् इत्यतः आरभ्य द्वि इति शब्दं यावन्तः शब्दाः वर्तन्ते ते शब्दाः तत्र त्यदादयः भवन्ति। तेषु च द्विशब्दः अन्तर्भूतः अस्ति एव। अतः कथयति अग्रे द्विशब्दस्य द्विवचनेषु परतः अत्वे कृते। एवं खलु,
द्विवचनेषु परतः द्विशब्दः यः वर्तते तस्मात् यदा द्विवचनसंज्ञकाः प्रत्ययः यदि एवं द्विवचनसंज्ञकः प्रत्ययः कश्चन एकः एव अस्ति इति नास्ति खलु। द्विवचनसंज्ञकाः प्रत्ययाः तु तत्र बहवः सन्ति। औ औ भ्यां भ्यां भ्याम् ओस् ओस् एवं खलु। अतः द्विवचनेषु परतः तेषां च सर्वेषां विभक्तिसंज्ञा अस्ति एव। परतः कथयति परतः अत्वे कृते अतः द्वि इत्यस्य अत्वं भवति। द्वि इत्यत्र यः अकारः तस्य अकारस्य द्वि इत्यत्र यः इकारः तस्य इकारस्य अकारत्वं भवति। द्व इति सिद्धं भवति। सम्यक्। रामवद्रूपाणि इत्यतः आह तर्हि अकारान्तता अस्य शब्दस्य अधुना सम्पन्ना एवं खलु। द्वितिशब्दः अधुना अकारान्तः लब्धः। ततः रामवद्रूपाणि अर्थात् राम इति शब्दस्य यथा अस्माभिः द्विवचनान्तानि रूपाणि पठितानि तद्वद् अस्यापि शब्दस्य द्विवचनान्तानि रूपाणि सर्वाणि तथैव भवन्ति। रामौ मूले पश्यन्तः स्मः खलु। द्वौ द्वौ अर्थात् तदेव रामौ रामौ द्वाभ्यां द्वाभ्यां तदेव यथा रामाभ्यां रामाभ्यां द्वौ द्वौ इत्यत्र वृद्धिरेच इत्यनेन वृद्धिः भवति एवं किल। ततश्च तत्र द्वाभ्यां द्वाभ्याम् इत्यत्र रामाभ्यां रामाभ्याम् इत्यत्र सुपि च इत्यनेन यथा दीर्घः कृतः तद्वत् प्रकृतेपि दीर्घः भवति। सम्यक्। द्वयोः द्वयोः ओस् ओसि परे ओसि च इत्यनेन एत्वं भवति। द्वे ओस् द्वे ओस् एचोयवायावः इत्यनेन तत्र अयादेशः भवति। द्वय ओस् द्वय ओस् द्वयोस् सस्य ऋत्वे विसर्गे सति द्वयोः इति रूपं सिद्धं भवति। षष्ठी द्विवचने सप्तमी द्विवचने च। समीचीनम्। ततः द्विशब्दविषये तु विशेषः सम्पन्नः अग्रे कथयन्नस्ति। द्विपर्यन्तानामेवेति किं पृच्छति तत्र मूले। द्विपर्यन्तानाम् इति किं नाम भाष्यकारस्य या इष्टिः वर्तते खलु सा इष्टिः कुतः वर्तते एवं खलु। तथा कुतः इष्यते भाष्यकारेण वा न वा। तर्हि तस्य उत्तरं दीयते भवान् भवन्तौ भवन्तः। कथयति युष्मदस्मदोः आत्वयत्वयलोपैः बाधात् किमः कादेशविधानाच्च तेषां त्यदादिषु अन्तर्भावेपि न दोषः इति प्रश्नः एवं खलु। नाम युष्मदस्मदोः युष्मच्छब्दस्य अस्मत्शब्दस्य च यः अन्त्यः दकारः वर्तते तस्य दकारस्य तु तत्र अत्वं भवितुं नार्हति। कुतः? यतः तत्प्रबाध्य नाम तत् अत्वं प्रबाध्य अग्रे अस्माभिः पठिष्यते। युष्मदस्मदोः आत्वम् अग्रे पठिष्यते, आत्वविधिः पठिष्यते, यत्त्वविधिः पठिष्यते, लोपविधिश्च पठिष्यते। एतैः विधिभिः अत्वविधेः नाम त्यदादिनामः इति अत्वविधेः बाधः करिष्यते एवं खलु। बाधः करिष्यते इति कृत्वा तत्र तयोः नाम शब्दयोः त्यदादिगणे अन्तर्भावः चेदपि या कापि आपत्तिः नास्ति। अत्वं न प्राप्स्यते। यतः तत्र आत्वयत्वलोपैः बाधः भविष्यति त्यदादिनामः इत्यस्य। ते च विधयः अग्रे पठिष्यन्ते अस्माभिः। आत्वयत्वयलोपादयः आत्वयत्वलोपादयः विधयः ये सन्ति ते युष्मदशब्दनिरूपणावसरे अग्रे पठिष्यते एवं किल। अग्रे कथयति
बाधात् किमः तर्हि किं शब्दविषये अपि चर्चा क्रियते यतः किं शब्दोऽपि तत्र वर्तते खलु किमः कादेशविधानात् च किमः कः इति अग्रे पठिष्यते तेन तु किं शब्दस्य स्थाने कादेशः उच्यते अतः सः कादेशः अपि अत्वं प्रबाध्य प्रवर्तेत एव अथ एतेषां तेषां केषाम् अस्मद् युष्मद् किम् इति एतेषां त्यदादिषु अन्तर्भावेऽपि नाम एतेषां त्यदादिषु नाम त्यदादयः परिगण्यमानाः वर्तन्ते तेषु यदि अन्तर्भावः क्रियते चेदपि न दोषः इति प्रश्नः नाम दोषः न भवति तर्हि कुतः त्यदादिषु एव एतेषामपि अन्तर्भावः न स्यात् कुतः द्विपर्यन्तानामेवेति द्विपर्यन्तानाम् एव इष्टिः इति कुतः उच्यते इति प्रश्नः तर्हि समाधानम् उच्यते भवान् भवन्तौ भवन्तः इति कथयति भवत्स इति स्थिते तत्र एकवचने आदौ भवान् इत्यत्र आदौ चर्चां कुर्वन् अस्ति भवत्स इति स्थिते उदिजाम् इति नुमि उदिजां सर्वनामस्थाने धातोः उदिजां सर्वनामस्थाने इति इत्यनेन सूत्रेण नुमि नुमागमः भवति का स्थितिः जायते भवनत स् तकारात् पूर्वमागत्य सः नुम् तिष्ठति भवनत् स् इति स्थिते उदिजाम् इति नुमि हल्ङ्यादिलोपे सोर्लोपः क्रियते किम् अवशिष्टं भवनत् संयोगान्तलोपे हल्ङ्यादिलोपे संयोगान्तलोपद्वारा कस्य लोपः भविष्यति तकारस्य का स्थितिः अवशिष्टा भवन अत्वसन्तस्य इति दीर्घे भवान् इति रूपं नाम रूपसिद्धिः कृत्वा दर्शिता भवान् इति रूपं भवति इति सम्यक् कथयति द्विपर्यन्तानाम् इत्यभावे नाम द्विपर्यन्ताः ये शब्दाः वर्तन्ते तेषामेव त्यदादि गणे अन्तर्भावः इति यदि नोच्येत द्विपर्यन्तानामेवेष्टिः इति वचनं यदि न क्रियेत कथयति अभावे तु भवत्स इति स्थिते तकारस्य अत्वे का स्थितिः जायेत तर्हि भव अस अत्वे कृते अतो गुणे एतेन पररूपं भवेत् इति पररूपे भव स इति स्थितिः एवं खलु पररूपे उदिजाम् इति नुमि एवं खलु तर्हि भव स इत्यवस्थायां भवन स इति स्थितिः भविष्यति नुमागमानन्तरं सर्वनामस्थाने इति दीर्घे भवान् स सुलोपे केन हल्ङ्यादिना हल्ङ्याभ्यो दीर्घः सुजुक्तं हल् भवान् न लोपे नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपे सति भवा इति स्यात् इति अनिष्टं रूपं स्यात् एवं खलु पूर्व उक्तरीत्या तु नकारस्य लोपः न सम्भवति सम्यक् तच्च उक्तमेव सा रूपसिद्धिरपि उक्ता एव अतः भवा इति अनिष्टं रूपं स्यात् यदि तत्र द्विपर्यन्तानामेवेष्टिः इति नोच्येत किञ्च त्यदादिषु तत्र अस्यापि अन्तर्भावः नाम द्विपर्यन्तानामे भवच्छब्दस्यापि अन्तर्भावः यदि त्यदादिषु क्रियेत तर्हि भवान् इति न लभ्येत भवा इति अनिष्टं रूपं स्यात् तथा च भवतौ इदानीं द्विवचने का आपत्तिः तद् वदन्नस्ति भवतौ इति स्थिते पूर्ववत्तकारस्य अत्वे नाम भवत् इत्यस्य त्यदादिनामः इत्यनेन अत्वं यदि त्यदादिषु अपि अयं शब्दः अन्तर्भाव्यते तर्हि अत्वे पररूपे भव औ पररूपं भव औ एवं खलु नुमि भवन औ दीर्घे भवान् औ कथयति भवानौ इति स्यात् इति भावः नाम भवानौ इति रूपं स्यात् इति परन्तु रूपं तु अपेक्षितं भवन्तौ तकारः तत्र अपेक्षितः तस्य अत्वं यदि स्यात् तर्हि तु भवानौ इति रूपं भवेत् भवानौ इति रूपं स्यात् इति भावः एवमेव बहुवचनेपि एतादृशी एव अनिष्टता स्यात् भवन्तः इति अपेक्षितं खलु भवन्तः इति न स्यात् भवानौ इति यथा वर्तते तावत् भवानः इति किमपि अनिष्टं भवानौ भवानः इति एवं रीत्या अनिष्टानि रूपाणि लब्धानि स्युः तानि इमानि अनिष्टानि रूपाणि यथा न लब्धानि स्युः तदर्थं
भवत् शब्दः यः अस्ति सः त्यदादिगणे पठितः न भवतु। अतः त्यदादिगणस्य तत्र यः सीमा वर्तते अथवा यः अवधिः वर्तते तस्य अवधेः सङ्कोचः भाष्यवार्तिकेन क्रियते। किं द्विपर्यन्तानामेवेष्टिः न त्यदशब्दादारभ्य द्विशब्दं यावत् यावन्तः शब्दाः पठिताः वर्तन्ते तत्र तेषामेव तत्र सर्वनाम क्षन्तव्यः त्यदादि तत्र त्यदादित्वं भवति। तेव शब्दाः त्यदादिगणे भवन्ति इति मन्तव्यं, न तु ततः बहिर्भूताः अपि। समीचीनं। ततः एवम् अग्रे कथयति व्याख्यातारं शृणुमः। विचारान्तरम् अस्ति द्विशब्दसम्बद्धमेव, परन्तु किञ्चित् विचारान्तरं गतं भवति। किं कथयति चेत् अथ यदुक्तं किमुक्तं समुद्योपसर्जनीभूतानां सर्वादिगणकार्यम् अन्तर्गणकार्यञ्च न भवति इति पूर्वम् अस्माभिः प्रतिपाद्यागतं खलु एतावत्। तत्र उक्तं किल समुद्योपसर्जनीभूतास्तु न सर्वादयः इत्युक्तं खलु। तत्र अयमेव अस्माभिः तस्य वार्तिकस्य व्याख्यानसन्दर्भे इदमेव खलु अस्माभिः पठितं। किं नाम सर्वादिगणकार्यम् अन्तर्गणकार्यञ्च तेषां न भवति। तत् स्मारयति। कथयति इति तत् स्मारयति, नाम इति यदुक्तं तत् स्मारयति। किं मूले पश्यन्तु। संज्ञायाम् उपसर्जनत्वे च नात्वम् इति। द्विशब्दः यदि संज्ञात्वेन व्यवह्रियमाणः वर्तते तदा त्यदादिनामः इति न प्रवर्तते। नात्वं सर्वाद्यन्तर्गणकार्यत्वात् एवं यतोहि त्यदादिनामः इति यद्वर्तते तद् कार्यं वस्तुतः सर्वादिगणकार्यमेव वर्तते। यतः त्यदादिगणः सर्वादिगणस्य अवान्तरगणः वर्तते। अतः यथा संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति सर्वेषां सर्वादिगणे पठितानां शब्दानां कृते प्रवर्तते अयं नियमः, तद्वत् त्यदादिगणे पठितेभ्यः शब्देभ्यः अपि प्रवर्तते इति भावः। सम्यक्। ततः उच्यते द्विर्नाम कश्चित् द्विः द्वयः इति। कथयति नाम इत्यव्ययं प्रसिद्धौ। नाम इति अव्ययम् अपि वर्तते, प्रसिद्ध्यर्थकम् अव्ययमपि वर्तते। समीचीनं। नाम कश्चन प्रसिद्धः वर्तते, तस्य नाम द्विः वर्तते, तस्य आख्या संज्ञा द्विः इति वर्तते। सम्यक्। द्विरिति प्रसिद्धः कश्चित् इत्यर्थः, नाम कश्चन द्विः इत्याख्यः प्रसिद्धः वर्तते इति। अग्रे कथयति व्याख्या अत्र च संज्ञाभूतस्य द्विशब्दस्य एकदविबहुवचनानि सन्ति। अत्र तु एकवचनमपि भवति, द्विवचनमपि भवति, बहुवचनमपि भवति। कश्चन एकः द्विः वर्तते, कश्चन एकः वर्तते यस्य नाम द्विः इति वर्तते। कौचन द्वौ स्तः ययोः नाम द्विः इति वर्तते। अतः तौ द्वि हरिवत् हरि। केचन त्रयः वा ततोपि अधिकाः वर्तन्ते येषां नामानि द्विः एवं रीत्या वर्तन्ते। ते सर्वेपि द्वयः हरयः इतिवत् व्यवह्रियन्ते इति भावः। तदेव कथयति अत्र च संज्ञाभूतस्य द्विशब्दस्य एकदविबहुवचनानि सन्ति। एकद्वित्र्यादिष्वपि द्विसंज्ञकत्वसम्भवादिति अभिप्रेत्य आह इति। एकद्वित्रयादिष्वपि एकवचने द्विवचने बहुवचने अपि
द्विसंज्ञकत्वसम्भवात् नाम द्विसंज्ञकत्वस्य सम्भवः भवत्येव, भवितुम् अर्हत्येव। अतः द्विः द्वयः एते प्रयोगाः एवं रीत्या व्यवह्रियन्ते। तर्हि संज्ञात्वपक्षे सर्वनामकार्यं न भवति इत्येकम्, अन्तर्गणकार्यमपि न भवति इति चापरं, किञ्च द्विशब्दः नित्यद्विवचनान्त एव इत्यपि न भवति। संज्ञा कस्यचित् द्वि इति वर्तते तर्हि तत्र एकवचनमपि भवति, द्विवचनमपि भवति, बहुवचनमपि भवितुम् अर्हति, क्लेशो नास्ति। अग्रे उच्यते अतिद्विरिति। मूले पश्यन्तु, द्वौ अतिक्रान्तः अतिद्विः हरिवत्, तस्यापि हरिवत् रूपाणि भवन्ति इति भावः। समीचीनं। तर्हि तत्र द्वौ अतिक्रान्तः कथयति व्याख्यातः, अत्यादयः क्रान्ताद्यर्थे द्वितीयया। इति समासः। द्वौ अतिक्रान्तः इति लौकिकविग्रहः भवति, अलौकिकविग्रहः भवति। द्वि ओस् अति, तत्र अत्यादयः क्रान्ताद्यर्थे इत्यनेन समासः भवति। प्रातिपदिकसंज्ञा सुब्लुक् अतिद्वि इति लभ्यते। तर्हि तत्र द्वौ अतिक्रान्तः यः सः अतिद्विः इति भवति। तत्र त्यदादिनामः इत्यनेन अत्वं न प्रवर्तते। कुतः? संज्ञोपसर्जनीभूतात् सर्वादयः। एवं खलु। त्यदादिकार्यं त्यदादिः सर्वादौ एव वर्तते इति कृत्वा सर्वादिगणस्य कृतस्य समग्रस्य गणस्य कृते यः नियमः उक्तः सः त्यदादिगणस्य कृते अपि उपस्थितः भवति। नाम त्यदादिगणपठितः शब्दः यदि कश्चन उपसर्जनभूतः वर्तते अथवा संज्ञाभूतः वर्तते तर्हि तस्य तत् कार्यम् अन्तर्गणकार्यं तत्र न प्रवर्तते। गणकार्यं किं? त्यदादिनामः इति। समीचीनम्। एवमेव अग्रे तत्र किमुक्तं? हरिवत् रूपाणि, नाम अतिद्विः, अतिद्वि, अतिद्वयः, अतिद्विम्, अतिद्वीन्, एवं रीत्या हरिवत् रूपाणि एव, हरिशब्दवत् रूपाणि अत्र अस्माभिः बोध्यानि। समीचीनम्। मूले व्याख्याता इङ्गितं कुर्वन्नस्ति परमद्वौ इति। मूले पश्यन्तु, प्राधान्ये तु परमद्वौ इत्यादि। यत्र तु द्विशब्दस्य प्राधान्यं वर्तते, समासे वा असमासे वा, समासे अपि प्राधान्यं भवितुम् अर्हत्येव। यथा तत्पुरुषे अतः एव कथयति व्याख्याता किं? कर्मधारयोऽयं परमौ च एतौ द्वौ च परमद्वौ। तत्र एकवचनं नास्ति, बहुवचनं च अपि नास्ति। कथयति? संज्ञोपसर्जनत्वाभावात् इह अत्वं न। नाम परमद्वौ इत्यत्र द्विशब्दस्य संज्ञात्वमपि नास्ति, उपसर्जनत्वमपि नास्ति, अतः अत्वं भवत्येव। अतः परमद्व औ वृद्धिरेचि परमद्वौ इति रूपं सिद्धं भवति। समीचीनम्। ततः आङ्गत्वेन पदाङ्गाधिकारपरिभाषया तदन्तग्रहणादिति भावः इति। नाम त्यदादिनामः इत्यपि तत्र अङ्गाधिकारे पठितं सूत्रम्। अतः पदाङ्गाधिकारे तस्य दन्तस्य च, अतः परमद्वीति द्विशब्दान्तादपि अथवा द्विशब्दान्तस्यापि तत्र अत्वं भवत्येव। अतः परमद्वौ इति रूपं तत्र सिद्धं भवति इति अभिप्रायः। समीचीनम्। इति त्यदादिनामः इति सूत्रगतः विशेषः। किञ्च एतद्व्याजेन अस्माभिः द्विशब्दविषये अपि विशेषः दृष्टः। त्यदादिनामः इत्यस्य अपेक्षा तु तत्र अग्रे प्रकरणेषु नितान्तं भविष्यत्येव। अतः अपेक्षायां सत्यां त्यदादिनामः इति सूत्रस्य व्यवस्था
एतत् सूत्रसम्बद्धा च विशिष्टा व्यवस्था या अस्माभिः पठिता द्विपर्यन्तानामे वेष्टिः इति च भाष्यवार्तिकमपि अस्माभिः बुद्धौ स्थापनीयं भवति। समीचीनम्। ततः प्रकृते इदानीं वयम् अग्रिमं विचारं प्रविशामः। अग्रे कथयति व्याख्याता अग्रे अग्रिमविचारे प्रवेशयन् अस्ति। किं कथयन् पश्यन्तु। उडूनि नक्षत्राणि अर्थात् उडूनि अर्थात् नक्षत्राणि इति भावः। उडूनि नक्षत्राणि इव लोमानि यस्य सः उडुलोमा। एवं खलु बहुव्रीहिः वर्तते। लौकिकविग्रहः अयं कः उडूनि इव लोमानि यस्य उडूनि अर्थात् नक्षत्राणि सः अर्थः उक्तः। अतः उडुजस् लोमञ्जस् इति अलौकिकविग्रहः भवति। अनेकमन्यपदार्थ इत्यनेन बहुव्रीहि समासः प्रातिपदिकसंज्ञा सुब्लुको उडुलोमन् इति शब्दः सिद्धः भवति। तस्य प्रथमाविभक्तेः एकवचने उडुलोमा यथा शर्मन् इत्यस्य शर्मा तद्वत् अत्र उडुलोमन् इत्यस्य उडुलोमा इति रूपं भवति। समीचीनम्। अग्रे उच्यते तस्यापत्यम् औडुलोमिः इति। उडुलोम्नः अपत्यम् औडुलोमिः इति भवति। कथम् औडुलोमिः इति शब्दः कुतः सिद्ध्यति? औडुलोमि इति इकारान्तशब्दः भवति। कथं सिद्ध्यति? मूले प्रदत्तं यद् रूपं वर्तते औडुलोमिः इति चेत् तदर्थं प्रक्रिया ईषत् स्मर्तव्या भवति। सम्यक्। यद्यपि तद्धितेषु विस्तरेण पठिष्यते। कथयति अग्रे पश्यन्तु। बाह्वादिभ्यश्च इति तत्र उडुलोमन् इति शब्दः बाह्वादिगणे पठितः। इदं सूत्रं चतुर्थाध्यायस्य अग्रे पठिष्यते तद्धितेषु। तेन इञ इति प्रत्ययः क्रियते अपत्यार्थकः। अतः उडुलोमन् इञ। उडुलोमन् इञ इत्यवस्थायां तत्र कथयति अग्रे न स्तद्धिते इति टिलोपः न स्तद्धिते नान्तस्य पदस्य टेर्लोपः स्यात् तद्धिते प्रत्यये परतः इति तस्य अर्थः। इदमपि सूत्रम् अग्रे पठिष्यते समासेषु पठिष्यते। तर्हि उडुलोमन् इ नैव अन् इत्यस्य लोपानन्तरम् उडुलोम् इ कथयति आदिवृद्धिः। तत्र एकं सूत्रमग्रे पठिष्यते तद्धितेषु चामादेः तेन आदिवृद्धिः भवति। अर्थात् यः वर्तते उकारः आद्यः तस्य स्थाने औ इति वर्णः आगच्छति इति भावः। अतः औडु लोम् इ औडुलोमि इति मूलशब्दः अत्र सिद्धः भवति। तस्मात् सुप्रत्ययः सस्य ऋत्विसर्गे सति औडुलोमिः इति रूपं तत्र सिद्धं भवति। समीचीनं। कथयति अस्य एकवचनद्विवचनयोः सर्वत्र हरिवद्रूपं नाम औडुलोमि शब्दः यः अस्माभिः साधितः मूलशब्दः तस्य शब्दस्य सर्वासु विभक्तिषु एकवचने द्विवचने च हरिवद्रूपाणि भवन्ति। औडुलोमिः औडुलोमि औडुलोमिम् औडुलोमि औडुलोमिना औडुलोमिभ्याम् औडुलोमये औडुलोमिभ्याम् औडुलोमेः औडुलोमिभ्याम् औडुलोमेः औडुलोमयो औडुलोम्योः औडुलोमौ हरौ इति वदम् औडुलोम्योः हे औडुलोमे हे औडुलोमी एवं रीत्या रूपाणि भवन्ति। परन्तु बहुवचने अस्ति तत्र कश्चन विशेषः। आम् आदौ किं कथयति तदाह औडुलोमिः औडुलोमी नाम मूले एकवचने द्विवचने च हरिवद्रूपाणि भवन्ति इति रूपद्वयं प्रथमाविभक्तेः उक्तवान्। अन्यासु विभक्तिषु च रूपाणि अस्माभिः उक्तानि एव एकवचने द्विवचने च। समीचीनम्। अग्रे कथयति बहुवचने तु उडुलोमाः इति। बहुवचने विवक्षिते सति तु तत्र उडुलोमाः इति प्रयोगः भवति। कथं तदेव अग्रे कथयन् अस्ति। तत्र मूले साक्षात् उक्तवान् एव खलु बहुवचने तु उडुलोमाः।
कथयति ननु तथा रूपं कथं व्याख्याता जिज्ञासामुत्पादयति बाह्वादिगणस्थत्वेन इयः प्रसङ्गात् एवं खलु बाह्वादिगणे उडुलोमन् इति शब्दः पठितः तस्मात् इय प्रत्ययः अपत्यार्थकः अस्माभिः विहितः औडुलोमि इति मूलशब्दः सिद्धः इकारान्तः तर्हि बहुवचने उडुलोमाः इति रूपं कुतः औडुलोमयः हरयः इतिवत् औडुलोमयः इति रूपं कुतो न इत्यत आह तर्हि समाधानं कथयति तत्र वार्तिकम् अस्ति यद्यपि इदं वार्तिकम् अपत्याधिकारेऽपि पठिष्यते परन्तु प्रकृते अपि प्रसङ्गानुरोधेन उच्यमानं वर्तते कथमस्ति वार्तिकं पश्यन्तु लोम्नोपत्येषु बहुष्वकारो वक्तव्यः इति लोम्नः पञ्चम्यन्तं पदं भवति अपत्येषु सप्तम्यन्तं भवति बहुषु सप्तम्यन्तं भवति बहुवचनान्तं अकारः इति प्रथमान्तं विधीयमानं प्रथमान्तं भवति वक्तव्यः इत्यपि प्रथमान्तं पदं भवति सम्यक् अस्य वार्तिकस्य अर्थं कथयन्नस्ति व्याख्याता पश्यन्तु लोमन् शब्दात् बहुष्वपत्येषु विवक्षितेषु नाम लोमन् शब्दात् बहूनि अपत्यानि यदा विवक्षितानि भवन्ति अपत्यानि नाम सन्ततयः विवक्षितेषु अकारः प्रत्ययः वक्तव्यः इत्यर्थः नाम अकार इति प्रत्ययः न अ इति प्रत्ययः इति भावः तत्र अवर्णात् कारप्रत्ययः वर्तते वर्णस्य कथनाय नाम केवल अरूपः प्रत्ययः एव अत्र भवति अ इति प्रत्ययः भवति इति भावः बहुषु बहुवचने एव एवं खलु बाह्वादीय इति मूले पश्यन्तु बाह्वादीयोपवादः नाम बाह्वादिभ्यश्च इत्यनेन सूत्रेण यः इय प्रत्ययः विधीयते तस्य इय प्रत्ययस्य अयम् अपवादः भवति इति भावः सम्यक् एवं खलु तर्हि तत्र कथयति अग्रे बाह्वादिगणात् विहितस्य इयः अपवादः इत्यर्थः सम्यक् तदनन्तरं पूर्णविरामः अपेक्षितः व्याख्यायां भवताम् अस्ति चेत् सम्यक् अन्यथा स्थापयन्तु अग्रे कथयति उडुलोमन् अ इति स्थिते नस्तद्धिते इति टिलोपः बहुवचनस्य अयं विषयः अत्र इय प्रत्ययः अत्र अप्रत्ययः इति भावः वार्तिकस्य तर्हि का स्थितिः उडुलोमन् अ इति स्थिते नस्तद्धिते इति लोपः एतेन लोपः भवति अन् इति टिभागस्य का स्थितिर्जायते उडुलोमु अ उडुलोम एवं खलु कथयति णित्वाभावात् कित्वाभावाच्चनादिवृद्धिः अर्थात् तद्धितेष्वचामादेः इति सूत्रं न प्रवर्तते किति च इति च सूत्रं न प्रवर्तते तद्धितेष्वचामादेः इत्यस्मै सूत्राय परतः णित् अथवा ङित् प्रत्ययः अपेक्षितः भवति अप्रत्ययस्तु नाम अ इति प्रत्ययस्तु ङिदपि नास्ति णिदपि नास्ति अथवा अन्यद् आदिवृद्धिविधायकं सूत्रं किति च इति पठिष्यते अग्रे तस्मै सूत्राय परतः कित् प्रत्ययः अपेक्षितः भवति परन्तु प्रकृते तु अ इति किदपि नास्ति अतः आदिवृद्धेः प्रसङ्गः एव नास्ति अतः कथ्यते उडुलोमशब्दः अकारान्तः बहुवचने अयं शब्दः अकारान्तः भवति अपत्यार्थकप्रत्ययभेदेन एव अस्य एकवचने द्विवचने इकारान्तता भवति औडुलोमि इति शब्दः भवति बहुवचने तु उडुलोम इति अकारान्तः एव शब्दः भवति सम्यक् कथयति तस्य सर्वत्र बहुवचनेषु रामवद्रूपम् इति भावः एवं खलु यथा रामाः तद्वत् उडुलोमाः उडुलोमान् उडुलोमैः उडुलोमेभ्यः उडुलोमेभ्यः उडुलोमान् उडुलोमेषु हे उडुलोमाः इत्यादीनि रूपाणि एव तत्र अस्माभिः बहुवचने ज्ञातव्यानि तर्हि उडुलोमिः औडुलोमिः औडुलोमी उडुलोमाः इति सावधानतया अत्र उडुलोमन् शब्दस्य अपत्यार्थकप्रत्ययस्य प्रयोगः अस्माभिः कर्तव्यः आम् यः तु मूलशब्दः उडुलोमन् तस्य तु भिन्नतया प्रत्ययः रूपाणि तस्य तु शर्मन् शब्दवत् रूपाणि उडुलोमा उडुलोमानु उडुलोमानः शर्मा शर्माणु शर्माणः इत्येवं रीत्या रूपाणि तस्य अवगन्तव्यानि परन्तु अपत्यार्थकस्य अयं विचारः क्रियमाणः वर्तते अतः
उलोम्नः अपत्यम् इत्यस्मिन् अर्थे एकवचने द्विवचने तु हरिवद्रूपाणि, बहुवचने रामशब्दवत् रूपाणि कथयति। इति इदन्तप्रकरणं मूले अपि उक्तम्। इति इदन्ताः नाम इकारान्ताः, इकारान्तपुल्लिङ्गशब्दाः एतावता सम्पन्नाः भवन्ति इति भावः। सम्यक्। इकारान्तपुल्लिङ्गशब्दानां विषये सर्वापि व्यवस्था उक्ता, या कापि व्यवस्था नावशिष्टा, या नोक्ता स्यात्। अतः इदानीं वयम् अग्रिमं स्वरं प्रति प्रविशामः। आरम्भाच्च स्मरामः। अकारान्तपुल्लिङ्गाः शब्दाः पठिताः, तदनन्तरं दीर्घ आकारान्तपुल्लिङ्गाः शब्दाः पठिताः, तदनन्तरं ह्रस्व इकारान्तपुल्लिङ्गाः शब्दाः पठिताः। अधुना क्रमः वर्तते दीर्घ ईकारान्तानां शब्दानाम्। इदानीम् अस्माभिः दीर्घ ईकारान्तानां शब्दानां विषये पठनीयं वर्तते। समीचीनम्। तत्र कथयति, किं कथयति पश्यन्तु। अथेदानीम् ईकारान्ताः निरूप्यन्ते इति व्याख्यातुः वचनं। नाम अधुना ईकारान्तपुल्लिङ्गशब्दाः निरूप्यन्ते। यथा अजन्तपुल्लिङ्गप्रकरणं वयं पठन्तः स्मः, तेषु अज्वर्णेषु दीर्घ ईकारवर्णः अस्माभिः स्वीकृतः वर्तते। तदन्ताः शब्दाः अधुना अस्माभिः पठ्यमानाः वर्तन्ते। समीचीनम्। कथयति तत्र वातप्रमीशब्दः द्विधा। नाम दीर्घ ईकारान्तेषु एतेन यः शब्दः स्वीकृतः वर्तते सः शब्दः वातप्रमी इति स्वीकृतः वर्तते। समीचीनम्। कथयति तस्य रूपसिद्धिविषये कथयति। तत्र वातप्रमीशब्दौ द्विधा, नाम प्रकारद्वयेन वातप्रमीशब्दः सिद्ध्यति। एवं खलु। कथयति माङ् माने इति धातोः ई प्रत्ययान्तः क्विबन्तश्च। नाम एकः वातप्रमीशब्दः काभ्यां प्रकृतिप्रत्ययाभ्यां सिद्ध्यति चेत् माङ् इति धातुः भवति मानार्थे। माङ् माने, तस्मात् कः प्रत्ययः? ई प्रत्ययः, औणादिकः सः प्रत्ययः भवति ई प्रत्ययान्तः। अग्रे कथयति क्विबन्तश्च। माङ् माने धातोः क्विप् प्रत्यये सत्यपि तत्र वातप्रमी इति रूपं सिद्धं भवति। प्रत्ययद्वयमपि कृतसंज्ञां भजते। ई प्रत्ययः अपि कृतसंज्ञकः, उणादिप्रत्ययः वर्तते, उणादीनामपि कृतसंज्ञा भवति। उणादयो बहुलम् इति अनुशासनात्। अपि च क्विप् प्रत्ययः अपि एषः कृतप्रत्ययः एव अत्र विवक्षितः वर्तते। समीचीनम्। अतः प्रकृते तत्र यः प्रथमः वर्तते तस्य व्युत्पादनम् अग्रे करोति। नाम ई प्रत्ययान्तविषये कथयति, तदेव व्याख्याता तत्र कथयन् अस्ति। तत्र प्रथमं व्युत्पादयति। ई प्रत्ययान्तः यः वर्तते तस्य व्युत्पादनं करोति। वातप्रमीरित्यादिना मूले पश्यन्तु। वातप्रमीः इति सूत्रमेव वर्तते, उणादिसूत्रं वर्तते। अग्रे पठिष्यामः, तस्य संख्या अपि कोष्ठकयोः दत्ता वर्तते। वातप्रमीः इति उणादिसूत्रेण माङः ई प्रत्ययः इति। माङ् इति धातोः ई प्रत्ययः अत्र उच्यते इति भावः। ततः अस्य शब्दस्य कथं सिद्धिः भवति
वातप्रमीति उणादिसूत्रेण इति एतस्मिन् विषये अग्रे उक्तं वर्तते। तं समग्रमपि विषयं वयं विस्तरेण अग्रिमे पाठे पठिष्यामः। अधुना तावत् अत्रैव वयम् अद्यतनं पाठम् उपसंहरामः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 70तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।